लिब्रियोफिस राइटर प्रलेखस्य मुद्रणं दर्शनं च इत्यस्मिन् मौखिकपाठे स्वागतम्। अस्मिन् पाठे वयम् अधस्तनबिन्दून् पठामः। प्रलेखस्य दर्शनं, प्रलेखस्य मुद्रणम्। अत्र वयम् अस्माकं ऑपरेटिंग सिस्टम त्वेन उबुन्तु लिनक्स 10.4 लिब्रियोफिस सम्पुट संस्करणं 334 च उपयुञ्ज्महे। अथ वयं लिब्रियोफिस राइटर स्थ दर्शकैः पर्यायैः अस्माकं पाठम् आरभामहे। राइटर मध्ये मूलतः बहुशः उपयुज्यमानौ द्वौ दर्शकौ पर्यायौ स्तः, तौ प्रिंट लेआउट, वेब लेआउट च। प्रिंट लेआउट पर्यायः मुद्रित प्रलेखः कथं दृश्येत इति दर्शयति। वेब लेआउट पर्यायः प्रलेखः जालगवेषके कथं दृश्येत इति दर्शयति। यदा भवान् HTML प्रलेखान् निर्मातुम् इच्छति तथा च यदा भवान् सम्पूर्णपटले सम्पादनार्थं प्रलेखं दर्शयितुम् इच्छति तदा इदम् उपयुक्तं भवति। प्रिंट लेआउट पर्यायम् अभिगन्तुं व्यू पर्यायं नुदतु, ततश्च प्रिंट लेआउट पर्यायं नुदतु। वेब लेआउट पर्यायम् अभिगन्तुं मेनु बार मध्ये व्यू पर्यायं नुदतु, ततः च वेब लेआउट पर्यायं नुदतु। एतत् पर्याय द्वयं विहाय भवान् फुल स्क्रीन मोड मध्ये अपि प्रलेखं दर्शयितुं शक्नोति। मेनु बार मध्ये व्यू पर्यायं नुदतु, ततश्च फुल स्क्रीन पर्यायं नुदतु। प्रलेखानां सम्पादनार्थं तथा च तान् प्रक्षेपणयन्त्रे प्रक्षेपयितुम् इदं फुल स्क्रीन मोड उपयुक्तं भवति। फुल स्क्रीन मोड निष्कासयितुं कीलफलके एस्केप कीलं नुदतु। वयं पश्यामः यत् प्रलेखः फुल स्क्रीन मोड निष्कासयति। अधुना व्यू मेनु मध्ये प्रिंट लेआउट पर्यायं नुदामः। अग्रतः गमनात् पूर्वं वयं इन्सर्ट्, मैन्युअल ब्रेक नुदित्वा पेज ब्रेक पर्यायं च चित्वा प्रलेखस्य कृते नूतनं पर्णं योजयामः। ततः ओके नुदतु। वयम् इदम् अन्यस्मिन् पाठे सविस्तरं पठिष्यामः। प्रलेखस्य दर्शनार्थम् अन्यपर्यायः झूम इति उच्यते। मेनु बार मध्ये व्यू पर्यायं नुदतु, ततश्च झूम नुदतु। भवान् पश्यति यत् अस्मत्पुरतः झूम एंड व्यू लेआउट संवादपिटकः उद्घटति। अस्य झूम फैक्टर, व्यू लेआउट च नाम्नः शीर्षके स्तः। झूम फैक्टर वर्तमान प्रलेखं दर्शयितुं झूम फैक्टर विन्यासयति, अपि च भवान् समानप्रकारस्य सर्वप्रलेखान् अनन्तरम् उद्घाटयितुं शक्नोति। अस्मिन् उपयुक्ताः पर्यायाः सन्ति यान् वयम् एकैकं चर्चयिष्यामः। ऑप्टिमल पर्यायस्य नोदनानन्तरं भवान् प्रलेखस्य उपकारकदर्शनं प्राप्नोति। फिट विड्थ एंड हाइट पर्यायः पर्णस्य विस्तार औन्नत्यानुसारानुगुणं प्रलेखं विन्यासयति, येन इदम् एकस्मिन् समये एकं पर्णं दर्शयति। इदं प्रलेखस्य नैकानां पर्णानां दर्शनं सम्पादनं च सुकरं करोति। फिट टू विड्थ इति अग्रिमपर्यायः असौ पर्णं तस्य विस्तारे विन्यासयति। 100% व्यू पर्यायः पर्णं तस्य वास्तविके आकारे दर्शयति। अग्रे अस्मत्सविधे वेरिएबल इति अतीव महत्वपूर्णः दर्शकपर्यायः अस्ति। वेरिएबल क्षेत्रे भवान् झूम फैक्टर अन्तर्भावयितुं शक्नोति यत्र भवान् प्रलेखं दर्शयितुम् इच्छति। यथा वयं वेरिएबल क्षेत्रे 75% इति मूल्यं लिखामः, ततः च ओके पिञ्जं नुदामः। तथैव आवश्यकतानुसारं प्रलेखानां दर्शनसम्पादनयोः सौकर्यानुसारं च झूम फैक्टर परिवर्तयितुं शक्यम्। संवादपिटके व्यू लेआउट इति अन्यत् वैशिष्ट्यम् अस्ति। व्यू लेआउट पर्यायः टेक्स्ट डॉक्युमेंट निमित्तम् अस्ति। असौ प्रलेखे विविध व्यू लेआउट न्यासानां परिणामदर्शनार्थं झूम फैक्टर न्यूनीकर्तुम् उपयुज्यते। अस्मिन् पर्णानाम् एकस्य पार्श्वे एकस्य तथा च एकस्य अधः एकस्य क्रमशः दर्शनार्थं ऑटोमेटिक सिंगल पेज च इति एतौ पर्यायौ स्तः। यथा यदि वयं झूम फैक्टर इत्यस्य अधः फिट विड्थ एंड हाइट पर्यायं चिनुमः, ततः व्यू लेआउट पर्यायस्य अधः सिंगल पेज पर्यायं नुदामः, अन्ते च ओके पिञ्जं नुदामः, तर्हि वयं पश्यामः यत् पर्णानि एकस्य अधः एकम् इति दृश्यन्ते। अधुना ऑटोमेटिक पर्यायं नुदतु, ततः च ओके पिञ्जं नुदतु। भवान् पश्यति यत् पर्णानि एकस्य पार्श्वे एकम् इति दृश्यन्ते। राइटर स्टेटस बार स्थं नियन्त्रकत्रयम् अपि प्रलेखस्य झूम व्यू लेआउट च इति परिवर्तयितुम् अनुमतिं करोति। वामतः दक्षिणपर्यन्तं
व्यू लेआउट चित्रकाणि इत्थं सन्ति सिंगल कॉलम मोड एकस्य पार्श्वे एकम् इति पर्णैः सह व्यू मोड ओपन बुक इव पर्णद्वयेन सह बुक मोड च वयं पर्णे झूम कर्तुं दक्षिणे अथवा अधिकपर्णानि दर्शयितुं वामभागे झूम स्लाइडर कर्षितुम् अपि शक्नुमः लिब्रियोफिस राइटर मध्ये प्रिंटिंग विषयकं पठनात् पूर्वं वयं पेज प्रिव्यू विषये किञ्चित् पठामः फाइल उपरि नुदतु पेज प्रिव्यू निर्दिशतु च यदा भवान् पेज प्रिव्यू मोड मध्ये वर्तमानं प्रलेखं दर्शयति तदा पेज प्रिव्यू बार आविर्भवति मुद्रणात् अनन्तरं भवदीय प्रलेखं कथं दृश्येत इति इदं मूलतः दर्शयति भवान् resume.odt सञ्चिकायाः पूर्वदर्शनं कर्तुं शक्नोति प्रिव्यू पेज इत्यस्य टूल बार मध्ये विविधाः नियन्त्रकपर्यायाः सन्ति झूम इन झूम आउट नेक्स्ट पेज प्रीवियस पेज प्रिंट निमित्तं च अपि अत्र पर्यायाः सन्ति पर्णस्य पूर्वदर्शनं तथा च लिब्रियोफिस राइटर मध्ये प्रलेखानां दर्शनं कथम् इति पठनात् अनन्तरं वयम् अधुना लिब्रियोफिस राइटर मध्ये प्रिंटर कथं प्रवर्तते इति पठिष्यामः सरलशब्दैः प्रिंटर नाम प्रलेखस्य मुद्रणार्थम् उपयुज्यमानम् उत्पादकयन्त्रम् अधुना प्रिंट इत्यस्य विविधपर्यायाः कथम् अभिगन्तव्याः इति पठामः टूल्स् नुदतु ऑप्शन्स् नुदतु लिब्रियोफिस राइटर इत्यस्य पार्श्वस्थं बाणं नुदतु अन्ते च प्रिंट इत्यत्र नुदतु पटले चयनार्थं पर्यायान् ददत् संवादपिटकः आविर्भवति अथ वयं डिफॉल्ट् सेटिंग्स् स्थापयामः ततः च ओक पिञ्जं नुदामः अधुना सम्पूर्णं प्रलेखं साक्षात् मुद्रयितुं टूलबार मध्ये प्रिंट फाइल डायरेक्टली चित्रकं नुदतु इदं शीघ्रमुद्रणम् इति उच्यते प्रिंट पर्यायं गत्वा डिफॉल्ट् सेटिंग्स् परिवर्त्य च मुद्रणम् आधिक्येन नियन्त्रयितुं शक्यम् मेनु बार मध्ये फाइल मेनु नुदतु ततः च प्रिंट उपरि नुदतु पटले प्रिंट संवादपिटकः आविर्भवति वयमत्र जनरल tab मध्ये जेनेरिक प्रिंटर पर्यायं चिनुमः प्रलेखस्य सर्वाणि पर्णानि मुद्रयितुं ऑल पेजेस् पर्यायः अस्ति यदि भवान् मर्यादितपर्णानि मुद्रयितुम् इच्छति तर्हि भवान् पेजेस् पर्यायं चित्वा क्षेत्रे संख्यां लेखितुं शक्नोति यथा वयमत्र 1 तः 3 टङ्कयामः इदं प्रलेखस्य प्रथमपर्णत्रयं मुद्रयिष्यति यदि प्रलेखस्य नैकाः प्रतिकृतयः करणीयाः तर्हि नंबर ओफ कॉपीज क्षेत्रे मूल्यं लिखतु वयं 2 लिखामः अधुना संवादपिटके ऑप्शन्स् tab नुदामः पर्यायाणाम् आवली पटले आविर्भवति यत्र भवान् प्रलेखं चेतुं मुद्रयितुं च शक्नोति वयं प्रिंट इन रिवर्स पेज ऑर्डर इति नाम्नः अङ्कनपिटकं पश्यामः असौ पर्यायः महतः उत्पादनस्य संग्रहाय उपकरोति अस्य विरुद्धस्थम् अङ्कनपिटकं नुदतु अधुना प्रिंट पिञ्जं नुदतु भवान् भवदीय पीडीएफ प्रलेखम् अपि मुद्रयितुं शक्नोति .odt प्रलेखः .pdf सञ्चिकायां कथं परिवर्तनीयः इति अस्माभिः दृष्टपूर्वम् उत्पीठे पूर्वम् एव पीडीएफ सञ्चिका रक्षिता अस्ति वयं पीडीएफ सञ्चिकायां द्विर्नोदनं कुर्मः अधुना फाइल पर्यायं नुदतु ततश्च प्रिंट इत्यत्र नुदतु वयं डिफॉल्ट् सेटिंग्स् स्थापयामः ततः च प्रिंट प्रिव्यू पिञ्जं नुदामः भवान् पटले सञ्चिकायाः प्रिव्यू पश्यति अधुना इदं मुद्रयितुं प्रिव्यू पर्णे प्रिंट थिस् डॉक्युमेंट चित्रकं नुदतु अत्र लिब्रियोफिस राइटर विषयकं स्पोकेन ट्यूटोरियल् समाप्यते अस्माभिः पठितं संक्षेपेण प्रलेखस्य दर्शनं प्रलेखस्य मुद्रणं व्यापिका परीक्षा राइटर मध्ये दिस् इस् लिब्रियोफिस राइटर इति टङ्कयतु प्रलेखस्य सम्पूर्णदर्शनार्थं फुल स्क्रीन पर्यायम् उपयोजयतु प्रलेखस्य ऑप्टिमल तथा च वेरिएबल दर्शनार्थं झूम पर्यायस्य उपयोगं करोतु वेरिएबल मूल्यं 50% इति विन्यासयतु ततः प्रलेखं दर्शयतु प्रलेखस्य पेज प्रिव्यू करोतु तस्य च पर्णस्य रेखाभिः सह प्रतिकृतिद्वयं करोतु अधस्तनसन्धाने उपलब्धं चलच्चित्रं पश्यतु तत् स्पोकेन ट्यूटोरियल् प्रकल्पं संक्षेपयति
भवत्सविधे उत्तमं बैण्डविड्थ नास्ति चेत् तद् अवारोप्य पश्यतु। स्पोकेन ट्यूटोरियल् प्रकल्पगणः स्पोकेन ट्यूटोरियल्स् उपयुज्य कार्यशालाः आयोजयति। ऑनलाइन परीक्षाम् उत्तीर्णेभ्यः प्रमाणपत्रम् अपि ददाति। अधिकज्ञानार्थं contact@spoken-tutorial.org इत्यत्र लिखतु। स्पोकेन ट्यूटोरियल् इति टॉक टू अ टीचर प्रकल्पभागः। असौ नेशनल मिशन ओन् एजुकेशन थ्रू आईसीटी MHRD भारतसर्वकारेण साहाय्यीकृतः। अस्य अधिकज्ञानं spoken-tutorial.org/nmeict-intro इत्यत्र उपलभ्यते। एतत् पाठार्थं घाग नन्दिन्या योगदानं कृतं। संपर्कार्थं धन्यवादाः।